ॐ त्रातारमिन्द्रमभितारमिन्द्रगं हवे हवे सुहवगं शूरमिन्द्रम् भुवेन शक्रम् पुरुहूतमिन्द्रज्ञः स्वस्ति नो मघवाधात्विन्द्रः लमिन्द्राय साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो इन्द्र स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तु दोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव पूर्वदिग्भागे इन्द्रः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ अग्निर्दाद्रविणम् वीरपेशा अग्निरर्षीयः सहस्रासनोते अग्निर्दिविहव्यमातता नाग्नेर्धामानि विभृता पुरुत्रा रम् अग्नये साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो अग्ने स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तु दोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता पुष्टिकर्ता पुष्टिकर्ता भव आग्नेयदिग्भागे अग्निः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ यमोदाधार पृथिवी यमो विश्वमिदम् जगत् यमाय सर्वमित्रस्थे यत्प्राणद्वायुरक्षितम् मम् यमाय साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो यम स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तु दोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव दक्षिणदिग्भागे यमः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ असन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषे अन्यमस्मदिच्छसात इत्यानमो देविरते तुभ्यमस्तु क्षम् निररतये साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो निररते स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तु दोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव निररतदिग्भागे निररतिः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ सधमादो अद्युम्नि नेरोर्ज एता अनिभृष्टा अपस्युवो वसानः पस्त्यासु चक्रे वरुणः सधस्थमपागुम् शिशुर्मातृतमा स्वन्तः वं वरुणाय साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो वरुण स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तु दोषम् शमय
अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव पश्चिमदिग्भागे वरुणः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ आनो नियुद्धिः शतिनेभिरध्वरम् सहस्रिणेभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व योऽयम् पातः स्वस्तिभिः सदा नः यम् वायवे साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो वायो स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तुदोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव वायव्यदिग्भागे वायुः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ सोमो धेनुकुम् सोमो अर्वन्तमाशुम् सोमो वीरम् कर्मण्यम् ददातु सादन्यम् विदच्छकम् सभेयम् पितुश्रवणय्यो ददाश तस्मै सम् सोमाय साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो सोमा स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तुदोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव उत्तरदिग्भागे सोमः सुप्रेतः सुप्रसन्नो वरदो भवतु ॐ सहस्राणि सहस्रधा बाहुवस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधे शम् ईशानाय साङ्गाय सपरिवाराय सायुधाय सशक्तिकाय नमः भो ईशान स्वाम् दिशम् रक्ष इमम् स्थानम् रक्ष अस्य स्थानस्य वास्तुदोषम् शमय अस्मिन् स्थाने आयुः कर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता पुष्टिकर्ता भव ऐशान्यदिग्भागे ईशानः सुप्रेतः सुप्रसन्नो वरदो भवतु।